योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्री गुरुभ्यो नमः। योग विद्या संप्रदाय प्रवर्तकेभ्यो महायोगिभ्यो नमः। राजयोग इति ख्यातस्य योगदर्शनस्य जिज्ञासूनां भवतां सर्वेषामपि उपयोगार्थं योगसूत्राणां लघुव्याख्यानं संस्कृतभाषया क्रियते। अत्र राजयोगः इति पातञ्जलियोगसूत्राणामेव अपरं नाम। एतैः सूत्रैः कथितस्य योगस्य राजयोगः इति किमर्थं नामकरणम्? अत्र दीपवत् राजते यस्मात् आत्मा सच्चिन्मय शिवः तस्मात् राजयोग इति ख्यातः इति पुराणेषु श्लोकं वयं स्मरामः। तद्रीत्या अस्य योगप्रकारस्य अभ्यसनेन आत्मा सच्चिन्मयः शिवः राजते, अतः एषः योगप्रकारः राजयोगः इति प्रसिद्धः। उपनिषत्सु तावत् आत्मदर्शनस्य महत्त्वं सर्वथा प्रतिपादितं। यथा आत्मा वा अरे द्रष्टव्यः श्रोतव्यः मन्तव्यः निदिध्यासितव्यः इति आत्मनः दर्शनं विहितं। पुनः तद्दर्शनं कथं करणीयम्, आत्मसाक्षात्कारः कथं करणीयः इत्यत्र आत्मसाक्षात्कारस्य साधनरूपेण कानिचन प्रदत्तानि। श्रवणं मननं निदिध्यासनमिति। अस्माभिः आदौ आत्मा कश्चन वर्तते इति ज्ञातव्यम्। आत्मनः अस्तित्वज्ञानार्थम् अस्माभिः उपनिषदः श्रोतव्याः। आत्मसाक्षात्कार साधनानि यानि शास्त्राणि भवन्ति तानि श्रोतव्यानि। एवं श्रवणेन आत्मा कश्चित् वर्तते इति ज्ञानं भवति। तावत्पर्यन्तम् अभावना इति कश्चन दोषः भवति, सः दोषः मनसः व्यपगच्छति। इदानीम् आत्मनः अस्तित्वविषये किञ्चित् ज्ञानं जातम्। परन्तु एतत् ज्ञानं केवलं श्रवणादेव भवति, ततः परं साधनं नास्ति इति केचन मन्यन्ते। अतः श्रवणमेव पर्याप्तं। यः शुद्धसंस्कृतमनसा श्रवणं करोति तस्य तावता एव फलं भवति इति तेषां मतम्। अपरेषां मतानुसारं श्रवणे कृते अपि विपरीतभावना मनसः न गच्छति। विपरीतभावना इत्यत्र आत्मा अस्ति इति ज्ञाते अपि आत्मनः स्वरूपविषये अस्माकं विभिन्नाः भावनाः, विरुद्धाः भावनाः भवितुम् अर्हन्ति। तासां भावनानां निराकरणार्थं मननं कर्तव्यम्, अर्थात् शास्त्रोक्तरीत्या तर्कः करणीयः, अस्माकं कृते पुनः पुनः न्यायः आश्रयणीयः इति मननम् इति कथ्यते। पुनः मननेनापि विपरीतभावना गच्छेत्, आत्मनः विषये निश्चयः भवेत्, परन्तु आत्मनः साक्षात्कारः श्रवणेन वा मननेन वा भवेद्वा इत्यत्र केचन विप्रतिपद्यन्ते। तेषां मतानुसारं तावत् मननानन्तरमपि निदिध्यासनं करणीयं भवति। निदिध्यासनं राजयोग अपरपर्यायम् इति वृत्तिकाराणां मतं। निदिध्यासनं नाम राजयोग एव। अर्थात् पातञ्जलसूत्रोक्तरीत्या ये योगम् अभ्यस्यन्ति ते तावत् निदिध्यासनं प्राप्य ततः आत्मसाक्षात्कारं प्राप्नुवन्ति। एतावत्पर्यन्तम् आत्मनः यत् श्रवणं कृतं मननं कृतं, इदानीं तस्य स्वरूपस्य साक्षात्कारः अनेनैव कर्तुं शक्यः इति। यावत्पर्यन्तं मनसः निरोधो न भवति तावत्पर्यन्तम् आत्मनः शुद्धः साक्षात्कारो न भवति इति कारणेन आत्मसाक्षात्कारस्य निदिध्यासनरूपेण अत्र विधानं कृतम् इति अस्माभिः ज्ञातव्यम्। यतः
एवं शरीरं प्राप्य वयं सर्वेपि आगताः। तत्र मनः इति अस्मान् एवं परिभ्रामयति। मनसः स्थितिं, मनसः वृत्तीनां स्थितिं, मनसः निरोध उपायम् इति सर्वं यदि वयं सम्यक् शास्त्रोक्तरीत्या जानीमः, अस्माकं जीवने अनुष्ठानञ्च कुर्मः तेषां, तर्हि अस्माकम् आत्मनिष्ठा योग्यता भवति। तदनन्तरम् अस्माकं भाग्यानुसारं फलमपि लभ्यते इति अत्र एवं राजयोगस्य महाकारुणिकेन पतञ्जलिमहर्षिणा प्रतिपादनं कृतं। तत्र पञ्चन्यूनद्विशतसङ्ख्याकानि सूत्राणि वर्तन्ते। तानि सूत्राणि 4 पादेषु विभक्तानि। योगसूत्राणि इत्युक्ते 95 सूत्राणि, 195 सूत्राणि इति अस्माभिः ज्ञेयम्। एतानि सूत्राणि तथा विषयानुसारं विभक्तानि दृश्यन्ते। तत्र आदौ समाधिपादः, यत्र समाधेः स्वरूपं, समाधिप्रकारः, समाधेः उपायः, ईश्वरः, ईश्वरस्वरूपम्, ईश्वरवाचकप्रणवस्वरूपम् इत्यादि सर्वमपि कथितं। प्रसङ्गवशात् समाधि साधनानि, परिकर्माणि निर्दिष्टानि, तथा सबीज निर्बीज समाध्योः स्वरूपं कथितम्। एतत् सर्वं प्रथमपादस्य विषयः। पुनः साधनपादः इति द्वितीयः पादः। साधनपादे किं प्रतिपादितं? पूर्वोक्तं समाधिस्वरूपं सर्वमपि उत्तमाधिकारिणः कृते, परन्तु ये मंदाधिकारिणः, मध्यमाधिकारिणः भवन्ति, ते एवं सहसा समाधिस्थितिं प्राप्तुं न शक्नुयुः, तर्हि ते योगमार्गमेव न आश्रयेयुः इति धिया साधनपादम् आरब्धवान् सूत्रकारः। तत्र साधनपादे सूत्रैः क्लेशानां स्वरूपं, क्लेशतनूकरणार्थम् अथवा क्लेशानां निवारणार्थं कर्मयोगस्य स्वरूपम् उक्त्वा, अष्टाङ्गयोगस्य स्वरूपम् उक्त्वा, अग्रे मध्यमाधिकारिणः अपि योगे तत्तत् फलं कथं प्राप्तुं समर्थाः भवेयुः इति दृष्ट्या सूत्राणि रचितवान्। एवं समाधि साधनपादद्वयेपि समाधिस्वरूपं तत् साधनस्वरूपमपि निगद्य, तदुत्तरम् एवं अभ्यासे कृते याः विभूतयः, याः सिद्धयः भवन्ति, तासां सिद्धीनां स्वरूपं तृतीयपादे विभूतिपादे कथितवान्। एवं विभूतिपादे विभूतीनां स्वरूपं प्रतिपाद्य, तदुत्तरं परमपुरुषार्थरूपं यत् कैवल्यं वर्तते, तस्य कैवल्यस्य स्वरूपं, तस्य कैवल्यस्य महत्त्वं निगदितवान् अन्तिमे कैवल्यपादे। एवं समाधि साधन विभूति कैवल्याख्य 4 पादेषु एतत् योगशास्त्रं निबद्धं वर्तते। एतस्य योगशास्त्रस्य अभ्यासेन वयं नूनमेव अस्माकं सर्वविध दुःखानि दूरीकर्तुं शक्नुमः इति। दुःखत्रयाभिघातात् जिज्ञासा तद् अपघातके हेतौ इति खलु ईश्वरकृष्णकारिका। तत्र यदा दुःखानाम् अभिघातः भवति, अर्थात् दुःखानां पीडा अस्माकं भवति, तर्हि मानवस्वभावः दुःखानि दूरीकर्तुम् इति कारणेन वयमपि दुःखानि परिजिहीर्षन्तः प्रयत्नं कुर्मः। तर्हि तत्र परिहारस्य साधनं किम् इति प्रयत्ने कृते अत्र महान् कश्चन साधनविशेषः उपस्थितो भवति योगरूपेण। तत्र योग इति मार्गः, योग इति लक्ष्यमपि भवितुमर्हति। जगति श्रूयमाणाः सर्वेपि योगप्रकाराः राजयोगस्य साधनरूपेणैव स्वीकर्तव्याः इति अस्माकं सम्प्रदायः। लययोगः, नादयोगः, वासनायोगः, चर्यायोगः, भावयोगः, भावनायोगः, शिवयोगः, विष्णुयोगः, अभावयोगः, अद्वैतयोगः, महायोगः इति ये केचन योगप्रकाराः श्रूयन्ते, तेषां सर्वेषामपि एक एव आश्रयः राजयोगः इति पतञ्जलिमहर्षिणाम् एतानि सूत्राणि, एतेषु सूत्रेषु प्रतिपादितः अयं योगः। अत्र निष्ठया दीर्घकालं यावत् यः कश्चन प्रयत्नं कुर्यात्, अभ्यासं कुर्यात्, सः अवश्यमेव एकाग्रतां प्राप्नुयात्, ततः मनसः निरोधं प्राप्नुयात्, ततः संप्रज्ञातसमाधिम् असंप्रज्ञातसमाधिं क्रमेण प्राप्य जीवन्मुक्तो भवेत्, ततश्च कैवल्यम् अनुभवेत्।
इति वस्तुतः शास्त्ररहस्यं। के कैवल्यं प्राप्नुवन्ति केन प्राप्नुवन्ति इति वक्तुं मादृशानाम् अधिकारो न भवति, यतः तत्सर्वमपि शास्त्रगतं गूढं रहस्यमिति कारणेन तत्र आत्मानं न व्यापारयामि। परन्तु अत्र योगेन कथिताः विषयाः अस्माकम् अनुभवविषयाः भवितुम् अर्हन्ति। यत्र एकस्य अनुभवस्य बलं भवति तत्र अपरमपि अनुभवं प्राप्तुम् अस्माकम् उत्साहो भवति इति कारणेन केचन अनुभवाः अत्र योगशास्त्रे कथिताः। तान् अनुभवान् प्राप्तुं केचन अधिकारिणः प्रयत्नम् अवश्यं कुर्युः। तेषां प्रयत्नस्य साफल्यमपि ते अवश्यमेव अनुभवेयुः इति कृत्वा अस्य शास्त्रस्य आरम्भः क्रियते। तत्र सम्पूर्णस्य शास्त्रस्यापि रहस्यम् एतत् इति मनसि स्थापनीयं यत् दृश्यं जगत् इति प्रकृतिः, द्रष्टा इति पुरुषः, पुरुषः इति चैतन्यं चितिशक्तिः, दृश्यम् इति प्रकृतिः, दृश्यमिति जडं, तस्य यः द्रष्टा सः चेतनः इति कारणेन तस्य सर्वदा तस्य ज्ञानं भवत्येव। परन्तु एकं पुनः लक्ष्ये स्थापनीयं यत् ज्ञानम् इति गुणानां धर्मः, प्रकृतेः धर्मः, न तु पुरुषस्य। अतः ज्ञानं भवति, ज्ञानी भवति, ज्ञानात् कैवल्यं भवति इत्यादि सर्वेपि विषयाः केवलं गौणाः, वस्तुतः प्रकृतिरेव सः परिणामविशेषः इति। अतः कस्यापि पुरुषस्य यथार्थतः बन्धः नास्ति, मोक्षो नास्ति, ज्ञानं नास्ति, अज्ञानमपि नास्ति, शुद्धः केवलः। तथापि मनसः संयोगवशात्, मनसः वृत्तीनां संयोगवशात् सः आत्मानं बद्धं मन्यते, संसारिणं मन्यते इति दुःखम् अनुभवति। तस्य दुःखस्य प्रहाणाय एतत् शास्त्रं प्रवर्तते। तदर्थं योग इति महत् शस्त्रम्। अत्र अस्माभिरपरमपि एकं तत्त्वं मनसि सन्धेयं यत् सांख्ये ये सिद्धान्ताः निगदिताः तेषां सिद्धान्तानाम् आधारेण एतत् योगशास्त्रं प्रवर्तते इति कारणेन तत्र सर्वापि सृष्टिः प्रकृतिपुरुषयोः संयोगेन भवति इति प्रथमः सिद्धान्तः। यत्र प्रकृतिपुरुषयोः संयोगो भवति ततः महत् अहङ्कारः, तन्मात्राणि, तन्मात्रेभ्यः पञ्चभूतानि, पुनः तस्मादेव अहङ्कारात् एकादश इन्द्रियाणि इति उत्पद्यन्ते। एकादश इन्द्रियेषु एकम् इन्द्रियं नाम मनः, अन्तरिन्द्रियं मनः इति तस्य नाम। सांख्यदर्शने एवं विवेकज्ञानात् अर्थात् प्रकृतेः धर्माणां, पुरुषस्य च धर्माणां पृथक् पृथक् ज्ञात्वा तस्मात् विवेकज्ञानात् पुरुषः कैवल्यं प्राप्नोति। यतः प्रकृतेः जडपदार्थानां सर्वेषामपि गुणपरिणामिरूपेण जातानाम् एतेषां सर्वेषामपि एकमेव प्रयोजनं पुरुषः एतस्य दर्शनं प्राप्नुयात्, पुरुषः केवली भवेत् इति। एवं विवेकज्ञानेन कैवल्यं सम्पाद्यते। यस्य कैवल्यं भवति तस्य कृते एषा प्रकृतिः नष्टा, अन्यस्य कृते प्रवर्ततां नाम इति उक्तं। परन्तु तत्र ईश्वरस्य प्रसङ्गः नागतः, ईश्वरस्य विषये कोऽपि विचारः न कृतः। अतः ईश्वरनिरपेक्षमेव कैवल्यं वर्णयन्तः ते सांख्याः तत्र दृश्यन्ते। इदानीं ततः मनोनिरोधः कथं करणीयः? सर्वेष्वपि विवेकज्ञानं किमर्थं न भवति? विवेकज्ञानम् अस्मासु न भवति इत्यस्य अवरोधः कः? केन कारणेन एतत् अवरुद्धं? तर्हि तस्य आवरणस्य निराकरणं कथं करणीयम्? अस्माकं सत्त्ववृद्धिः कथं करणीया? अस्माकं शुक्लगुणः कथं वर्धनीयः? ततः विवेकज्ञानं कथं प्राप्तव्यम्? अग्रे कैवल्यस्य कृते अर्हता कथं सम्पादनीया इति एतत् सर्वमपि क्रमेण तस्मिन् दर्शने न लभ्यते। तत् सर्वमपि योगदर्शने क्रमेण सरलरीत्या प्रायोगिकरीत्या प्रतिपादितं दृश्यते। अतः योगशास्त्रमिति सांख्यस्यैव यद्यपि अनुसरणं करोति तथापि तस्य पृथगेव अस्तित्वं साधनप्रतिपादनक्रमे। अतः अत्र साधनानि सन्ति, साध्यमिति उभयोरपि दर्शनयोः एकमेव कैवल्यं। योगशास्त्रोक्तरीत्या अभ्यासं कुर्वन्तः सर्वे सांख्ययोगदर्शनप्रतिपादितं कैवल्यं प्राप्तुं शक्नुयुः इति शास्त्रकाराणां मतम्।
अत एव सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः इति भगवद्गीतायाम् उक्तम्। सांख्यं योगं च केवलं बालाः वदन्ति पृथक् पृथक् दर्शनद्वयमिति, न पण्डिताः। यतः यत् सांख्यैः प्राप्यते तद् योगिभिरपि गम्यते। अतः सांख्यं योगः इति द्वयमपि एकमेव लक्ष्यम् उद्दिश्य प्रवर्तमानं दर्शनम् इति अस्माभिः ज्ञातव्यम्। अतः एवं बाह्यजगतः प्रतिनिधिरूपेण, प्रकृतेः प्रतिनिधिरूपेण एकं मनः अन्तः वर्तते सर्वेषामपि। तथा चैतन्यम् इति चितिशक्तिः, एनर्जी इति वदन्ति, सा चितिशक्तिरपि वर्तते सर्वेषां। चितिशक्तिः यद्यपि शुद्धा तथापि प्रकृतेः प्रतिनिधिरूपेण वर्तमानस्य मनसः अर्थात् आलोचनस्य, चिन्तनस्य सन्निधिवशात्, सामीप्यवशात् एकस्य धर्मः अपरत्र, अपरस्य धर्मः अत्र एवं संक्रमते, परस्परं संकरः भवति, संक्रमः भवति। वस्तुतः बुद्धिधर्माः केवलं तत्र प्रतिफलन्ति, चैतन्ये न गच्छन्ति। उदाहरणार्थं स्फटिकस्य पार्श्वे वयं रक्तपुष्पं स्थापयामः तर्हि रक्तपुष्पं कदापि स्फटिकं रक्तं न करोति, केवलं स्वकीयं रक्तवर्णं तत्र प्रतिफलति। एवं अत्रापि बुद्धिसत्त्वम् अथवा मनः इति स्वकीयं सुखदुःखादि धर्मं तत्र प्रतिफलति। चैतन्यं तस्य चेतनत्वम् अत्र प्रतिफलयति। अनेन रूपेण केवलं परस्परप्रतिबिम्बः भवति इति कारणेन यावत्पर्यन्तं द्वयोः असङ्कीर्णता भवति, द्वयोः एकत्र अवस्था भवति, तावत्पर्यन्तं भोगः इति। यदा द्वयोः धर्माः पृथक् पृथक् ज्ञाताः तदा पुरुषः केवलो भवति, तस्य पुनः गुणैः सह सम्बन्धो नास्ति। यतः यद् मनः पुरुषाय जगतः सर्वस्यापि भोगं प्रयच्छति तन्मनः लीयते, शान्तं भवति इति कारणेन तस्य पुरुषस्य कृते तत् कैवल्यं भवति इति एकम्। परन्तु कैवल्यस्य कृते यः प्रयतते तस्य प्रयतमानस्य एवं मध्ये विभिन्नानि ऐश्वर्याणि लभ्यन्ते, विभिन्नाः सिद्धयः लभ्यन्ते, तासामपि वर्णनं तत्र कृतं। परन्तु ताभिः सिद्धिभिः सः मोहितो भवति चेत् तस्य पुनः अग्रे योगाभ्यासः कुण्ठितो भवेदिति कारणेन एताः सिद्धयः यद्यपि आवश्यकाः तथापि तत्र तासां विषये मनः तावत् मूढं मा भूत् इति अग्रे तासां निराकरणमपि योगशास्त्रे कृतम्। एवं यम, नियम, आसन, प्राणायाम, प्रत्याहार, धारणा, ध्यान, समाधि इति 8 योगाङ्गानां प्रतिपादनमपि अस्मिन्नेव योगशास्त्रे कृतं वर्तते। तथा एतेषां योगाङ्गानां दीर्घकालं निरन्तरं यावत् सत्कार्यैः सह अनुष्ठानं क्रियते तर्हि अवश्यमेव योगाङ्गानां फलं लभ्यते इति निश्चप्रचम्। यतः यमानां, नियमानां, आसनानां, प्राणायामानां तथा प्रत्याहारप्रकाराणां तथा धारणाप्रकाराणां, ध्यानप्रकाराणाम् एवं समाधिप्रकाराणां च अभ्यासः निरन्तरं करणीयः इति अत्र सूच्यते। तदैव सः अभ्यासः दृढभूमिर्भवति, तस्य अभ्यासस्य फलं तेन अनुभूयेत। अन्यथा कञ्चित् कालं यावत् कृत्वा यदि त्यज्यते तर्हि तस्य अभ्यासस्य फलं न प्राप्नुयात् सः योगी इति मत्वा अत्र एवं निर्देशः कृतः। तत्र योगिनः त्रिविधाः भवन्ति। केचन युञ्जानाः, केचन योगारूढाः, अन्ये आरुरुक्षवः इति। आरुरुक्षवः इति केवलम् अधम मन्दाधिकारिणः, तदुपरि युञ्जानाः भवन्ति, अर्थात् योगाभ्यासं कुर्वन्तः भवन्ति मध्याधिकारिणः। केचन आरुरूढाः भवन्ति, अर्थात् उत्तमाधिकारिणः, योगस्थितिं प्राप्तवन्तः इति। अनया रीत्या तत्र मन्द, मध्यम, उत्तम अधिकारिणां कृते तानि तानि फलानि दर्शितानि, तानि तानि साधनानि दर्शितानि इति सर्वमपि समाकलय्य अत्र प्रदर्शितम् इति कारणेन एतत् योगशास्त्रं राजयोग इति विख्यातं वर्तते सर्वत्रापि भुवने। अतः एतस्य राजयोगस्य सम्यक् अभ्यासार्थं सर्वे भवन्तः प्रयत्नं कुर्वन्ति। तत्र मम एतद् व्याख्यानं
किञ्चित् उपयोगी भवतु इति सत्सङ्कल्पेन एतदारभ्यते। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अथ योगानुशासनम्। योगदर्शनस्य यदा वयं सिद्धान्तान् पश्यामः, सर्वमपि योगदर्शनं साङ्ख्यदर्शने आधारितमिति कारणेन तत्र साङ्ख्यदर्शनस्यापि प्रमुखाः सिद्धान्ताः के इति अस्माभिः ज्ञातव्यं भवति। साङ्ख्यदर्शनमिति कपिलमहर्षिणा प्रवर्तितम् एकं दर्शनं। साङ्ख्यं नाम विवेकः, ज्ञानम् इत्यर्थः। संख्या समीचीना, सम्यक् ख्यातिः, अर्थात् सम्यक् ज्ञानं, विवेकख्यातिः इति तस्य अर्थः। साङ्ख्यदर्शने तावत् 25 तत्त्वानि स्वीकृतानि। यथा सत्त्वगुणः, रजोगुणः, तमोगुणः इति 3 गुणाः विद्यन्ते। एतेषां त्रयाणामपि गुणानां समाना या अवस्था भवति सा प्रकृतिः इति साङ्ख्यदर्शने कथ्यते। सत्त्वरजस्तमोगुणानां साम्यावस्था प्रकृतिः इति। एतस्य दृश्यमानस्य सर्वस्यापि जगतः मूलकारणम् एषा प्रकृतिः इति साङ्ख्यसिद्धान्तः। परन्तु एकस्याः प्रकृतेः सर्वा सृष्टिर्न भवति। अतः केवला प्रकृतिः न कर्त्री इत्यपि तेषां सिद्धान्तः। अतः तत्र पुरुषतत्त्वम् इत्यपि एकं विद्यते। तत् पुरुषतत्त्वं चैतन्यरूपं भवति। चैतन्यमेव पुरुषः इति। एषा प्रकृतिः यदा पुरुषतत्त्वेन एकीभवति तदा प्रकृतिपुरुषसंयोगः तत्कृतः सर्गः, अर्थात् जडस्य चैतन्यस्य च यदा संयोगो भवति ततः एषा सृष्टिर्भवति इति। तर्हि यदा जडा प्रकृतिः चैतन्यरूपः पुरुषश्च एकीभवतः तयोः संयोगादेव एषा सृष्टिर्भवति। तर्हि प्रथमा सृष्टिः का इत्यत्र साङ्ख्यदर्शने तावत् महत्तत्त्वम् इति एकं स्वीकृतम्। अर्थात् प्रकृतेः पुरुषस्य संयोगेन प्रथमं यत् तत्त्वं जायते तत् महत् तत्त्वम्। महत् इति अस्मिन् दर्शने बुद्धिः इति। तर्हि बुद्धितत्त्वम् आदौ जायते। तस्मात् तत्त्वात् अग्रे अहङ्कारः इत्युत्पद्यते। अभिमानोऽहङ्कारः, अभिमान एव अहङ्कारः इति तत्र सिद्धान्तः। तादृशात् अहङ्कारात् अग्रे जडानि पञ्चतन्मात्राणि, इतः 11 इन्द्रियाणि च उत्पद्यन्ते। जड तन्मात्रेभ्यः अग्रे गत्वा पञ्चमहाभूतानि च उत्पद्यन्ते। अनया रीत्या आहत्य 25 तत्त्वानि साङ्ख्यदर्शने स्वीकृतानि। सम्पूर्णा सृष्टिः एतेभ्यः तत्त्वेभ्यः एव इति तैः सिद्धान्तितम्। अत्र नागेशभट्टानुसारमपि वयं यदा परिशीलयामः तदा एतत् ज्ञायते यत् साङ्ख्यदर्शने यावन्ति तत्त्वानि प्रोक्तानि ततः अग्रे नवीनानि तत्त्वानि योगदर्शने स्वीकृतानि वा इति यदा वयम् अनुशीलयामः तदा ज्ञायते केवलम् ईश्वरतत्त्वम् इति एकं योगदर्शने पृथग् रूपेण स्वीकृतं। तस्य चर्चा अग्रे भविष्यति। एतादृशं साङ्ख्यदर्शनम् अवलम्ब्य
प्रवर्तमानं योगदर्शनम् इति अस्माभिः ज्ञातव्यम्। अस्मिन् योगदर्शने ये केचन सांख्यसिद्धान्ते अकथिताः अथवा सांख्यदर्शनस्य बलेन अग्रे अनुष्ठाने ये केचन विषयाः अस्माभिः स्वीकर्तव्याः ते अस्मिन् योगदर्शने कथिताः। अतः यदा योगदर्शनस्य आरम्भो भवति तदा अस्माभिः सांख्यदर्शनस्य आधारोऽपि मनसि निधातव्यो भवति। इदानीं योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन यः अपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिः आनतोऽस्मि। अस्य श्लोकस्य अयमर्थः। पतञ्जलि महामुनिम् अहं प्राञ्जलिः नमस्करोमि इति। तत्र पतञ्जलि महामुनिना किं कार्यं कृतं? तत्र योगेन चित्तस्य मलं यः अपाकरोत् इति एकं वाक्यम्। अर्थात् यः महर्षिः योगशास्त्रेण मनसः मलं दूरीकृतवान् सः पतञ्जलि महर्षिः, तम् अहं नमस्करोमि इति एकं वाक्यम्। पदेन वाचाम् इति द्वितीयम्। अर्थात् यः पतञ्जलि महर्षिः पदेन अर्थात् व्याकरणशास्त्रेण महाभाष्य ग्रन्थेन वाचां मलं दूरीकृतवान् अर्थात् अस्माकं भाषायाः मलान् अर्थात् दोषान् दूरीकृतवान् तं पतञ्जलि महर्षिम् अहं प्राञ्जलिः नमस्करोमि। इदानीं तृतीयं वाक्यं मलं शरीरस्य च वैद्यकेन अर्थात् शरीरस्य दोषानपि यः वैद्यशास्त्रं विरचय्य दूरीकृतवान् तं पतञ्जलि महामुनिम् अहं नमस्करोमि इति अस्य श्लोकस्य अर्थः। एवं योगसूत्राणां प्रवर्तयितुः पतञ्जलि महर्षेः मङ्गलस्मरणं कृत्वा योगसूत्राणाम् आरम्भः इदानीं क्रियते। आदौ अथ योगानुशासनम् एतत् योगसूत्राणाम् आद्यं सूत्रम्। अथ इति अस्य शब्दस्य कः अर्थः? अथ इति विभिन्नेषु अर्थेषु प्रयुज्यते। तथापि अस्मिन् योगदर्शने आरम्भे कस्मिन् अर्थे अयं शब्दः प्रयुक्तः इति यदा वयं चिन्तयामः तदा ओङ्कारश्च अधशब्दश्च द्वाविमौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मात् माङ्गलिकावुभौ इति पौराणिकः कश्चन श्लोकः स्मर्यते। तेन श्लोकेन एतत् प्रतिपादितं यत् पुरा सृष्टेः आरम्भे ब्रह्मणः कण्ठं भित्त्वा द्वौ शब्दौ विनिर्गतौ तौ कौ ओङ्कारश्च अधशब्दश्च। ओङ्कारः प्रणवः, अध इति शब्दः इति एतौ द्वौ शब्दौ सृष्टेः आरम्भे ब्रह्मणः कण्ठात् विनिर्गतौ इति। अतः सृष्टेः आरम्भे जात इति कारणेन अस्य शब्दस्य माङ्गलिकत्वं विद्यते। अर्थात् अयं शब्दः माङ्गलिकः, शुभप्रदः इति। अतः कस्यापि शुभकार्यस्य आरम्भे ओम् इति अथवा अथ इति आरम्भः क्रियते इति अस्माकं सम्प्रदायः। अत्रापि प्रथमसूत्रे अथ योगानुशासनम् इति आरम्भः कृतः। अत्र अधशब्दस्य कः अर्थः? अथ इति मङ्गलम् इत्यर्थः। अन्यथा इतः परम् इत्यपि एकः अर्थः विद्यते। अत एव व्यासभाष्ये कथ्यते अथ इति अधिकारार्थे
एतत् शास्त्रम् अधिकृतं वेदितव्यम् इति च। अर्थात् वस्तुतः सर्वाणि शास्त्राणि सर्वेषां कृते भवन्ति, तथापि एकैकं शास्त्रम् अध्येतुं तस्मिन् शास्त्रे यत् कथितं तत् फलं प्राप्तुं च कस्यचन पुरुषस्यैव अधिकारो भवति। अतः एतत् योगशास्त्रं सर्वेषां कृते भवति चेदपि तत्र केचन अधिकारिणः भवन्ति, त एव स्वेन अधिकारेण एतत् फलं प्राप्तुं शक्नुवन्ति यत् योगशास्त्रे प्रतिपादितम्। अतः अथ इति ये केचन अधिकारिणः सन्ति तेषां कृते इदानीं योगदर्शनस्य प्रतिपादनं क्रियते इति तात्पर्यम्। अथ योगानुशासनं। योगानुशासनं नाम योगस्य अनुशासनं। योगस्य अर्थात् यः अग्रे कथयिष्यते तस्य योगस्य अनुशासनम्, अनु पश्चात् शासनम् अर्थात् बोधनं, शिष्यते अनेनेति शासनम्। अत्र वस्तुतः एतद् योगशास्त्रं हिरण्यगर्भात् प्रवृत्तम् इति ज्ञायते। तर्हि हिरण्यगर्भो योगस्य वक्ता नान्यः कदाचन इति यदुच्यते तदनुसारं हिरण्यगर्भात् आगतम् एतत् शास्त्रमिति कारणेन एतद् पतञ्जलिमहर्षेः स्वबुद्धिकृतं केवलं नास्ति, पतञ्जलिमहर्षिः एतेषां सर्वेषां सिद्धान्तानां समन्वयिता इति अस्माभिः ज्ञातव्यम्। अतः परम्परया प्राप्तमिदं शास्त्रम् इति द्योतयितुम्, इति ज्ञापयितुं पतञ्जलिमहर्षिः तत्र आदौ सूत्रे निबध्नाति अनुशासनम् इति। अर्थात् एषा परम्परा हिरण्यगर्भात् आगता इति तत्र अर्थः। अथ योगानुशासनम्। इदानीं योगस्य पारम्परिकं ज्ञानं बोध्यते, प्रतिपाद्यते इति तस्य अर्थः। तर्हि अनुशासनम् इत्यत्र किम् अभिप्रेतं भवेत्? अनुशासनम् इत्यत्र योगस्य लक्षणं, योगस्य प्रकाराः, योगस्य उपायाः, योगस्य फलम् इति एतत् सर्वमपि अनुशासनम् इत्यनेन शब्देन बोध्यते। अत्र योगः इति कः भवति इति कस्यापि मनसि ज्ञातुम् इच्छा भवेत्। तर्हि तल्लक्षणं, योगस्य किं लक्षणम् इति अग्रे द्वितीयसूत्रेण कथ्यते। योगः इति अयं शब्दः युज युजिर् इति धातुद्वयादपि निष्पद्यते। युज समाधौ, युजिर् योगे इति धातुद्वयं धातुपाठे दृश्यते। तस्मात् धातुद्वयादपि अयं शब्दः निष्पाद्यते। तर्हि योगस्य कः अर्थः? योगो नाम उपायो भवति, योगो नाम ध्यानं भवति, समाधिर्भवति। अतः योगः इति अस्य शब्दस्य विभिन्नेषु सन्दर्भेषु विभिन्नाः अर्थाः ग्रहीतुं शक्याः। यथा योग, सन्नहन, उपाय इत्यादि अर्थेष्वपि दृश्यते। अतएव भगवद्गीतायां यदा वयं पश्यामः अर्जुन विषादयोगः इत्यत्र योगस्य उपाय इति अर्थः। अतः यत् उपेयपर्यन्तम् अस्मान् प्रापयति सः उपायः अर्थात् योगः। अत्र वस्तुतः साधनमपि योगः, साध्यमपि योग एव। यतः येन मार्गेण वयम् अग्रे अस्मिन् क्षेत्रे चलामः सः योगः, गत्वा अग्रे यत् फलं वयं प्राप्नुमः तदपि योगशब्देनैव कथ्यते। अतः उभयदापि योगशब्दस्य अत्र अर्थः ग्रहीतुं शक्यः। अथ योगानुशासनम् इत्यनेन सूत्रेण एतदेव इदानीं ज्ञापयितुम् इष्यते पतञ्जलिमहर्षिणा यत् इदानीं मङ्गलबोधकं, मङ्गलप्रदम् अधशब्दम् उक्त्वा योगस्य
पारंपरिकं ज्ञानं वयं प्राप्तुं प्रयत्नं कुर्मः इति। वस्तुतः पतञ्जलिमहर्षिणा तावत् परम्परया प्राप्तं ज्ञानम् अस्मिन् शास्त्रे निबध्यते। अत एव इदानीम् अथ योगानुशासनम् इत्युक्त्वा तस्य आरम्भः महर्षिणा कृतः। वस्तुतः शास्त्रप्रवृत्तिः त्रिधा भवति।